सर्वेषां स्वागतम्। वयं तैत्तिरीय उपनिषदि आनन्दवल्ली इत्यस्मिन् विभागे तृतीयं मन्त्रम् इत्युक्ते तृतीय अनुवाकः। तत्र विषयः कः इति वयम् इदानीं यत्किञ्चित् ज्ञातुं प्रयत्नं कुर्मः। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। मन्त्रः कः इत्युक्ते प्राणं देवा अनुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति। तस्यैष एव शरीर आत्मा यः पूर्वस्य तस्मात् एतस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः तस्य यजुरेव शिरः ऋक् दक्षिणपक्षः सामोत्तरः पक्षः आदेश आत्मा अधर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति इति तृतीयः अनुवाकः। उत्तममस्ति। अत्र उपनिषत् अपि पश्यतु, अस्मान् मन्दम् अन्तः नयति इत्युक्ते वयं पूर्वं केवलम् अन्नमय पुरुषः इति शरीरस्य विषये ज्ञातवन्तः, सत्यं खलु? दक्षिणं पूर्वभागम् इति, उत्तरम् अधोभागम् इति, आकाशः इति मध्ये भवति इति। अनन्तरं तस्य अन्नमयस्य अन्तः प्राणमयः अस्ति इति। प्राणमयस्यापि उपरि वायुः, अधः वायुः, मध्ये वायुः समानः इति। सर्वस्य प्राणमयस्य अन्नमयस्यापि शिरः, पाणिपादौ, चक्षुः, नासिका, मुखम् इत्यादि अवयवानि भवन्ति इति। इत्युक्ते अन्नमयम् इत्युक्ते बहिः दृश्यमानमस्ति, प्राणमयः इत्युक्ते अन्तः अस्ति इति वयम् एतावता पठितवन्तः। तदेव अत्र वदन् अस्मिन् मन्त्रे इतोपि अन्यदेकं तत्र पदं स्थापयति। तत् किं? मनोमयः पुरुषः। सः कथं भवति, कीदृशः भवति, कुत्र भवति इति अत्र अस्माकम् अस्मिन् मन्त्रे सूचयति। इत्युक्ते प्राणं देवाः अनुप्राणन्ति मनुष्याः पशवः च ये प्राणः हि भूतानाम् आयुः तस्मात् सर्वायुषम् उच्यते। आयुः इत्युक्ते किं? जीवनं किल? जीवमेव आयुः इत्युक्ते सदैव प्राणः। अतः प्राणः एव जीवनमिति, प्राणः एव सर्वमिति, प्राणः एव सर्व औषधमिति। औषधम् इत्युक्ते किं? वयं पूर्वं पठितवन्तः। तत्र किं? शरीर बाधां नाशयति, दूरं करोति इति औषधम्। तत्र
शरीरस्य वयं यत्र बाधाम् अनुभवामः तत् यत् दूरं करोति तत् औषधं वस्तुतः औषध शब्दस्य अर्थम् इति स्वीकुर्मः तर्हि अत्र वदति सर्वम् एव ते आयुः यन्ति ये प्राणं ब्रह्म उपासते ये अस्माकं प्राणः यः अस्ति सः एव ब्रह्मा इति प्राणस्य उपासनां ये कुर्वन्ति तेषां वदति पश्यतु प्राणः हि भूतानाम् आयुः भूतः इत्युक्ते प्राणिः किल पशुः पक्षी सर्वमपि तत्र पुरुषः इति एव सर्वेषामपि आयुः एव प्राणः प्राणः एव आयुः तेषां जीवनं तस्मात् सर्वायुषम् उच्यते अतः सर्व आयुषं प्राणः तस्मादेव भूतानि जायन्ते तस्मादेव भूतानि वर्धन्ते तस्मादेव भूतानि तत्र अन्तिमं निष्क्रमणमपि कुर्वन्ति इति वयम् अन्नस्य विषये ज्ञातवन्तः अनन्तरं प्राणस्य विषये ज्ञातवन्तः अत्र ज्ञानं किम् आवश्यकं प्राणः एव ब्रह्मा इति ये उपासनां कुर्वन्ति तस्याम् एषः पूर्णः स वै एषः पुरुषविधः स एव तस्य पुरुषविधताम् पुरुषविधः इत्युक्ते तादृशः शतं जीवति यः प्राणः एव ब्रह्मा इति ज्ञात्वा ब्रह्मणः उपासनमेव प्राणस्य उपासनम् इति यस्य ज्ञानं भवति प्राणमेव उपासते सः सर्वायुष्मान् भवति संपूर्ण आयुष्मान् भवति संपूर्ण आयुष्मान् इत्युक्ते शतं जीवति इति शतम् इत्युक्ते पूर्णसङ्ख्या तत्र संख्या इति न संपूर्णं जीवति इति तात्पर्यम् अयं पुरुषः विदः तस्य यजुः एव शिरः एवम् अत्र मनः इत्यपि उक्तवान् किल अनन्तरं तदेव प्राणस्य अन्तः एव मनः अस्ति मनोमयः पुरुषः तस्य शिरः यजुः यजुर्वेदः इति तस्य दक्षिणपार्श्वः इत्युक्ते ऋग्वेदः इति तस्य उत्तरपार्श्वः सामवेदः इति तस्य आदेशः तस्य आत्मा इति एतत् सर्वं कः वदति अथर्व अंगीरस इति मुनिद्वयम् अथर्वः इति एकः मुनिः अथवा ऋषिः अंगीरसः इति अन्यः ऋषिः ओके एते उक्तवन्तः एते अतः एते एतस्य मन्त्रस्य प्रतिष्ठा इत्युक्ते आधारं पुच्छ एतस्य मन्त्रस्य आधारभूतौ एतौ ओके अथर्व अंगीरस इति तदपि एषः श्लोकः भवति इति अत्र तात्पर्यम् इत्युक्ते देवाः इत्युक्ते किम् अग्न्यादिदेवताः अग्न्यादिदेवताः इत्युक्ते किम् अस्माकं चक्षुरादि इन्द्रियाणि प्रति इन्द्रियस्यापि अस्माकम् आर्गान्स् इति वदामः किल प्रति इन्द्रियस्यापि एकः देवः भवति अग्निः इत्युक्ते अत्र चक्षुः इति तत्र पूर्वमपि वयं पठितवन्तः मनः इत्युक्ते चन्द्रः इति ओके बुद्धिः इत्युक्ते इन्द्रः इत्युक्ते सर्वमपि सः पालयति इति सर्वमपि चक्षुरादि इन्द्रियाः एव अग्न्यादिदेवताः प्राणम् अनुसरति इन्द्रियाः सर्वम् इन्द्रियाणि इत्युक्ते अन्नमयम् इति चिन्तयतु एते सर्वेपि प्राणम् अनुसरति यदि प्राणः नास्ति जीवः एव न भवति किल कस्य अनुसरणं भवति अतः प्राणन्ति इत्युक्ते ते तदा प्राणव्यापारं कुर्वन्ति इत्युक्ते प्राणस्य कार्यं कुर्वन्ति मनुष्याः पशवः च ये प्राणं तत्र
भूतानाम् आयुः यस्मात् इत्युक्ते भूतानाम् आयुः इत्युक्ते जीवनमेव प्राणः। भूताः इत्युक्ते पशवः पक्षयः मनुष्याः सर्वे अपि। तस्मात् सर्वायुषम् आयुषम् उच्यते। अतः सर्वायुषं सम्पूर्ण आयुषम् एव आयुषम् इत्युक्ते जीवनम् इति वदन्ति। तर्हि ये प्राणं ब्रह्म इति उपासते, प्राणः एव ब्रह्म इति ये उपासनां कुर्वन्ति ते सर्वमेव आयुः यन्ति, सम्पूर्ण आयुषु प्राप्नुवन्ति। प्राणो हि भूतानाम् आयुः इति पुनः उक्तवन्तः। तत्र द्विरुक्तिः इति वदन्ति किल, तदा तस्मात् सर्वायुषम् उच्यते। अतः सर्वेषां समानं भवति प्राणः। अतः सर्वेपि प्राणः एव जीवनम् इति जानातु, प्राणः एव ब्रह्म इति जानातु। एतत् अस्माकम् अन्तः अस्ति तत् इति उच्यते। तथा शरीरः आत्मशरीरम् इति यदा वदति अस्माकं मनसि किम् आगन्तव्यम्? अन्नमयकोशः। कोशः इत्युक्ते अन्नमयपुरुषः, अन्नमयस्य स्मरणम् आगन्तव्यम्। प्राणः इत्युक्ते प्राणमयस्य स्मरणम् आगन्तव्यम्। अस्मिन् मन्त्रे एव नूतनतया उक्तवन्तः मनोमयः इति, तत् अग्रे पश्यामः। यः एष एव पूर्वस्य तस्य अन्नमयस्य, पूर्वम् इत्युक्ते वयं प्रथमम् अन्नमयविषये एव उक्तवन्तः किल, अन्नमयपुरुषस्य विषये एव वयं पूर्वं चर्चितवन्तः। अतः पूर्वम् उक्तस्य विषये अत्र प्रस्तावनं करोति। अन्नमयस्यापि तस्मात् वा एतस्मात् पूर्वोक्त अन्नमयस्य प्राणमयात् प्राणमयस्यापि अन्यः अस्ति, सः मनोमयः, मनोमयकोशः अथवा मनोमयपुरुषः। स्पष्टम् अवगच्छति वा? बाह्यशरीरं सर्वम् अन्नम्, अन्तः सर्वं प्राणम्, इतोपि अन्तः कश्चन अस्ति, सः मनः। तत् मनोपुरुषः, मनोमयः कोशः। अन्तरः, अन्तः बहु अभ्यन्तरः आत्मा, तेन एषः प्राणमयः पूर्णः। तत् मनोमयस्यापि सम्पूर्णम् अस्ति। प्राणमयः सर्वमपि मनोमयेन पूर्णः अस्ति सर्वम्। स एव एषः मनोमयात्मकः पुरुषः, पुरुषाकृतिः। तस्य इत्युक्ते प्राणात्, तस्याः प्राणात्मनः पुरुषविधताम् इत्युक्ते पुरुषाकृतिः यदस्ति तदनुसृत्य अयं मनोमयः पुरुषाकारः। तदा मनोमयः अपि पुरुषाकारं वहते। तस्य मनोमयस्य यजुः एव तस्य शिरः। यजुर्वेदः शिरः इति, ऋग्वेदः दक्षिणपक्षः इति, सामवेदः उत्तरपक्षः इति, आदेशः इति अपि अस्ति। तत् मध्ये यदस्ति तत् ब्राह्मणम् इति। ब्राह्मणम् इत्युक्ते पुनः आदौ चिन्तनीयं। वयम् आरण्यकाः, ब्राह्मणाः, संहिताः इति वयं वेदस्य अङ्गाः इति वयं पठितवन्तः। तत्र उपनिषत् इति, तत्र यदस्ति तत् ब्राह्मणः इति। उपदेश अर्हं विशेषान्, मन्त्रोपदेशे ये विषयाः सन्ति, ये विशेषाः सन्ति, तान् सूचयति ब्राह्मणम्। तत् वेदस्य एकम् अन्तर्भागः अस्ति। वेदान्तः एव वेदस्य अन्तर्भागेषु एकः अस्ति ब्राह्मणः इति। तदा एव आत्मस्वरूपः इति अथर्व अंगीरस मन्त्राः वदन्ति। अथर्वेण उक्तम्, अंगीरसेन सूचितम् इति कारणात् अथर्व अंगीरसौ एतस्य पुच्छस्वरूपौ इत्युक्ते प्रतिष्ठा आधारभूतौ इति अस्य श्लोकस्य मन्त्रस्य तात्पर्यम्।
अवगतं वा? स्थूलरूपेण किमस्ति? अन्नमयपुरुषः, प्राणमयपुरुषः, मनोमयपुरुषः। अस्माकम् अत्र अद्य विशेषेण ज्ञानं किम् आवश्यकं? प्राणः एव ब्रह्मा इति कुत्रापि गमनं नास्ति, कुत्रापि अटनं नास्ति। अस्माकं प्राणः यः अस्ति तत्र यदस्ति सः एव ब्रह्मा इति यदि अन्तः यदि विचारः अस्ति सः संपूर्ण आयुष्य इत्युक्ते संपूर्ण जीवनं संपूर्णम् इत्युक्ते यथा जीवनीयं तथा जीवति। भगवतः अपेक्षानुगुणं तस्य जीवनं भवति इति तद् एकवारं तत्र मन्त्रं पठित्वा पुनः समापयामः चेत् प्राणं देवानुप्राणन्ति देवात् अग्न्यादिदेवताः अस्माकं चक्षुरादीन्द्रियाः इति उक्तवन्तः। मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः पशवः मनुष्यापि तेषां भूतिः तेषां जीवनमेव प्राणः इति तस्मात् सर्वायुष्यमुच्यते। अतः सर्वमपि आयुष्यमेव प्राणः एव इति उच्यते। सर्वमेव त आयुर्यन्ति एतत् सर्वेपि आयुष्य एव प्राप्नुवन्ति। ये प्राणं ब्रह्मोपासते प्राणमेव ब्रह्मा इति ये उपासनां कुर्वन्ति यः तत् उपासते प्राणो हि भूतानाम् आयुः प्राणः एव सर्वेषां तत्र भूतानाम् आयुः भवति। तस्मात् सर्वायुष्यम् उच्यते इति तस्य एव शरीर आत्मा य पूर्वस्याम् अन्नमयम्। शरीर आत्मा अन्नमयः, प्राणस्य आत्मा तस्य अन्तः अस्ति। तस्माद् वा एतस्मात् प्राणमयात् अन्नमयात् प्राणः प्राणमयात् अन्यः अपि अस्ति सः मनोमयः। तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य यजुरेव शिरः ऋग् दक्षिणः पक्षः सामः उत्तरपक्षः आदेश आत्मा इत्युक्ते ब्राह्मणम् इति पठितवन्तः। अधर्व अंगीरसः पुच्छम् इत्युक्ते प्रतिष्ठा आधारभूतौ तदपि एष श्लोको भवति इति तृतीयः मन्त्रः उत्तममस्ति। अत्र आनन्दवल्ली पठन्तः स्मः। अतः अस्माकम् अन्तः किमस्ति तस्य तत् ज्ञानम् अस्माकं भवति। अतः आनन्दं भवेत्, अस्माकं सर्वे आनन्दम् अनुभवामः। स्वस्ति।